सुमकस्येकदन्तस्याकविलोकितकर्णिकाः विकटादिग्धराजा गणाधिपः धूमकेतुरगणात्यक्षपालचन्द्रो गजाननः वक्रन्दश्चात्पगन्नाहेरम्बः सन्नपूर्वजः षोडशेतानि नामानि जपणे श्रियाददे विद्यारम्भे विवाहे प्रवेशे निध्यमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तत्र जायते। ॐ भ्यां नमः, उमामहेश्वराभ्यां नमः, वाणीगणगर्भाभ्यां नमः, ऋषिपरम्पराभ्यां नमः, अरुणदेवविश्वाभ्यां नमः, श्रीसीतारामाभ्यां नमः, श्रीमातापितृभ्यो नमः, इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, मण्डपदेवताभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो वेदेभ्यो आगतां स्वामिभ्यो नमो नमः। नमस्कारं कुर्यात्। आदौ यजमानस्य हस्तं प्रक्षाल्य हस्तं प्रक्षाल्य अच्युताय नमः, ॐ अनन्ताय नमः, ॐ गोविन्दाय नमः। पुनः हस्तं प्रक्षाल्य ॐ केशवाय नमः, ॐ नारायणाय नमः, ॐ माधवाय नमः, ॐ गोविन्दाय नमः, ॐ विष्णवे नमः, ॐ मधुसूदनाय नमः, ॐ त्रिविक्रमाय नमः, ॐ वामनाय नमः, ॐ श्रीधराय नमः, ॐ ऋषिकेशाय नमः, ॐ पद्मनाभाय नमः, ॐ दामोदराय नमः, ॐ सङ्कर्षणाय नमः, ॐ वासुदेवाय नमः, ॐ प्रद्युम्नाय नमः, ॐ अनिरुद्धाय नमः, ॐ पुरुषोत्तमाय नमः, ॐ अधोक्षजाय नमः, ॐ नारसिंहाय नमः, ॐ अच्युताय नमः, ॐ जनार्दनाय नमः, ॐ उपेन्द्राय नमः, ॐ हरये नमः, ॐ श्रीकृष्णाय नमः, ॐ श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्त भूतपिशाचाः एते भूमि भारताः एते जानुविरोधेन ब्रह्मकर्म समारभे। शुभाभ्यां शुभे गोवने मङ्गले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरे दिक्प्रदेशे कृष्णागोदावर्योर्मध्यप्रदेशे मुद्दकुन्दातटे भाग्यनगरे शालिवाहन्तके बौद्धावतारे अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन प्रभवादि सच्चिदम्बराणां संवत्सरे दक्षिणायने हिमवन्तऋतौ पुष्यमासे शुक्लपक्षे अद्य द्वितीयायां शुभदिशौ वासरः वासरस्य भानुवासरे पूर्वाषाढा नक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषविशिष्टाय अस्यां शुभदिशौ भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य अपारकौरौशील्यवात्सल्यौदार्य ऐश्वर्यसौन्दर्यमहोदये श्रियपदयेः जगत्कुटुम्बिनः जगत्पञ्चनात्मं लीलयावदेवस्य ॐ श्रीहरिहरपुत्रम् आनन्दचित्तम् अय्यप्पस्वामिनः कृपया श्रीमान् श्रीमतः गोत्रोद्भवस्य पुनर्गोत्रोद्भवस्य गङ्गाब्रह्मचण्डिनादेस्य गृहपत्न्याः काव्यारड्डिनामधेयस्य सुपुत्रिकायां नाम्नीं वैष्णवी सुप्रसन्नामधेयस्य तन्मयनामधेयस्य सह कुटुम्बस्य सपरिवारस्य सभान्तरस्य। रामानुजगोत्रोद्भवस्य रवीन्द्रकुमारमहोदयनामधेयस्य सह कुटुम्बस्याम्। कश्यपगोत्रोद्भवस्य रवीन्द्रकुमारमहोदयनामधेयस्य सह कुटुम्बस्य सपरिवारस्यां सर्वेषां प्रजानां सर्वेषां ప్రాణినాం చ విచ్చేసినటువంటి नौतम गोत्रोद्भवस्य श्रीमतः भारत सर्वकारस्य गृहमन्त्रिणः श्री अमित शाह नाम्नः एतन्नामकस्य सकुटुम्बस्य सपरिवारस्य విచ్చేసినటువంటి అయ్యప్ప స్వాములు భక్తులు పుర ప్రజలందరూ కూడా ఒకసారి మీ గోత్రము మీ పేరు కూడా చెప్పుకుని అందరూ నమస్కారం కూర్చొని చెప్పేటువంటి సంకల్పం అందరూ కూడా శ్రవణం చేయండి. సహకుటుంబస్య సపరివారస్య సబాంధవస్య సర్వేషాం ప్రజానాం సర్వేషాం ప్రాణినాం చ క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య సిద్ధ్యర్థం అఖండ ఆయుః ఆరోగ్యతా సిద్ధ్యర్థం ధర్మార్థ కామమోక్షాస్య చతుర్విధ ఫల పురుష సిద్ధ్యర్థం ఆధ్యాత్మిక ఆదిదైవిక।